सप्तमपरिच्छेदः तत्त्ववर्णनम्। अतवश्यामि विशतं वर्णनं बन्धमोक्षयोः अग्राह्यमपि कृष्णस्य कृपया पण्डितोऽप्यहं पुरुषे बुद्धिसंयोगात् सङ्कल्पो हृदि सम्भवेत् सङ्कल्पान् जायते कामादि स्मरति प्रभुं कृष्णविस्मरणं बन्धो मोक्षः कृष्णानुचिन्तनं कामोदयाति हृदये कृष्णं विस्मरति स्वयं कृष्णं विस्मृत्य संसारे भ्रमन्तं मायया क्वचित् आत्मानं स्मारयन् पदि कृष्णो राधा प्रचोदितः कामान् हित्वा शनैः कृष्णस्मरणात् साधुसङ्गजात् अप्राकृतं स्वस्वरूपं कृष्णार्धमनुविन्दति देहादयो ह्यान्मनस्तु संयोगात् चिन्मया इव विभान्ति देभ्यः स्वात्मानं भावये सर्वदा पृथक् न मे जरा न मृत्युर्वा न सुखं दुःखमेव च कृष्णांशभूतो अहमात्मा सच्चिदानन्दलक्षणः कृष्णांशभूतमात्मानं गोपीभावेन चिन्तयन् प्राप्नुयात् परमानन्दं तस्य दास्यं सुदुर्लभम्। कृष्णांशभूतमात्मानं गोपीभावेन चिन्तयन् प्राप्नुयात् परमानन्दं तस्य दास्यं सुदुर्लभं। हृदये यस्य कामोऽस्ति तस्य दूरधरो हरिः श्रीमद्भागवते नैव नूनं कामो विनश्यति कृष्णमात्मसिदमपि न हि जानात्यविद्यया श्रीगुरो करुणाले सा कृष्णं जानाति चात्मनि इति श्रीकृष्णप्रेमी महाप्रभुविरचितं श्रीकृष्णभक्तिरसोदयं सप्तमपरिच्छेदः सम्पूर्णं। प्रेमिकेन्द्र सद्गुरु महाराज की जय। राधिकारमण भक्त कुतूहललाल की जय। माधुरी रमण प्रेमिकेन्द्र महाराज की जय।